Videos. Switch on your videos. Namaste, everyone. A warm welcome to this monthly Pournima Sri Lalita Sahasranama Parayana. So now we will do the invocation of Lord Ganesha and Lalita Devi, and then we'll start with the Parayana. I request everyone to sit comfortably. Join your hands, close your eyes, take a deep breath for prayer. Om. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावास स्मरे नित्यं आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकम् नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो। ॐ। ॐ। सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलीस्फुरत्तारानायकशेखरां स्मितमुखीं आपीनवक्षोरुहां पाणिभ्यां मणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिका। ॐ। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुश पुष्पबाणचापां अणिमादिभिरावृतां मयूखैः अहमित्येव विभाववे भवानी। ॐ श्रीमात्रे नमः। Start. ఓం శ్రీమాత్రే నమః. శ్రీమాత శ్రీ మహారాజ్ఞి శ్రీమత్ సింహాసనేశ్వరి చిదగ్నికుండ సంభూత దేవకార్య సముద్యత ఉద్యద్భాను సహస్రాభ చతుర్బాహు సమన్విత రాగస్వరూప పాషాఢ్య క్రోధాకారాంకుశోజ్వల మనోరూపేచ్ఛుకోదండ పంచతన్మాత్ర సాయిక నిజారుణ ప్రభాపూర మజ్జద్ బ్రహ్మాండ మండల చంపకాశోక పున్నాగ సౌగంధికల సత్కచ గురువిందమణి శ్రేణి కనత్కోటీరమండిత అష్టమీ చంద్ర విభ్రాజ దళికస్థల శోభిత ముఖ చంద్ర కలంకాభ మృగనాభి విశేషక వదన స్మర మాంగళ్య గృహ తోరణ చిల్లిక వక్త్రలక్ష్మీ పరివాహ చలన్ మీనాభలోచన నవ చంపక పుష్పాభనాసా దండ విరాజిత తారాకాంతి తిరస్కారి నాసాభరణ భాసుర కదంబ మంజరీ క్లుప్త కర్ణపూర మనోహర తాటంకయుగలీభూత తపనోడుపమండల పద్మరాగ శిలాధర్ష పరిభావి కపోల భూః నవ విద్రుమ బింబశ్రీ నెక్కారి రదనచ్చదాం శుద్ధ విద్యాంకురాకార ద్విజ పంక్తి ద్వయోజ్వల కర్పూర వీటికామోద సమాకర్ష దిగంతర. నిజ సల్లాప మాధుర్య వినిర్భర్జిత కచ్చపి మందస్మిత ప్రభాపూర మజ్జత్ కామేశ మానస అనాకలిత సాదృశ్య చుబుక శ్రీ విరాజిత కామేశ బద్ధ మాంగళ్య శ్రోతృ శోభిత కందర కనకాంగద కేయూర కమనీయ భుజన్విత రత్నగ్రేవేయ చింతాకలోల ముక్తా ఫలన్విత కామేశ్వర ప్రేమ రత్న మణిపతి పనిస్తని నాభ్యాలవాల రోమాలి లతా ఫల కుచద్వయీ లక్ష్య రోమలతాదార తాసమన్నేయ మధ్యమా స్తన భారదళ నద్య పట్టబంధ పవిత్రయ అరుణారుణ కౌసుంభ వస్త్ర భాష్య తత్కృతి రత్న కింకణి కారమ్య రచనా దామ భూషిత కామేశ జ్ఞాత సౌభాగ్య మూర్ధనోరుద్వయీన్విత మాణిక్య మకుటాకార కామద్వయ విరాజిత ఇంద్రగోప పరిక్షిప్త స్మరతూనాభజంగిక గూఢగుల్ఫ కోమవృష్ట జైష్ణు ప్రపన్మత్వాన్విత నఖదీదీతి సంచన్న సమజ్జసతమో గుణ పదద్వయ ప్రభాజాల పరాకృత సరోరుహ సింజానమణి మంజీర మండిత శ్రీ పదాంబుజ మురాళీ మంద గమన మహాలావణ్య సేవది. सर्वारुणानवद्यांगी सर्वाभरणभूषिता शिवकामेश्वराकस्था शिवस्वाधीनवल्लभ सुमेर मत्यशृङ्गस्य श्रीमन्नगरनायिका चिन्तामणि गृहान्तस्थ पञ्चब्रह्मसनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागर मध्यस्थ कामाक्षी कामदायिनी देवर्षि संगात तूय मुन्यात्म वैभव भण्डासुर वधोदुक्त शक्तिसेना समन्विता संपत्करी समारूढ़ सिंदूर व्रज सेविता अश्वरूढ़ निष्ठिताष्ट कोटि कोटि विरावृता चक्रराज रथारूढ़ सर्वायुध परिष्कृता गेय चक्र रथारूढ़ मंत्रिणी परिसेविता गिरिचक्र रथारूढ़ दंडनाद पुरस्कृता ज्वालामालिनी काक्षिप्त वर्णि प्राकार मध्यगा बंडसेन वधोदुक्त शक्ति विक्रम हर्षिता। नित्य पराक्रम टोप निरीक्षण समुत्सुक ಬಂಡಪುತ್ರ ವಧೋರುಕ್ತ ಬಾಲ ವಿಕ್ರಮನಂದಿತ ಮಂತ್ರಿನ್ಯಂಬ ವಿರಚಿತ ವಿಷಂಗ ವದತೋಷಿತ ವಿಶುಕ್ರ ಪ್ರಾಣಹರಣ ವಾರಾಹಿ ವೀರ್ಯನಂದಿತ ಕಾಮೇಶ್ವರ ಮುಖಾಲೋಕ ಕಲ್ಪಿತ ಶ್ರೀ ಗಣೇಶ್ವರ. महागणेश निर्भिन्न विघ्न यंत्र प्रहर्षिता भंडासुरेंद्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी खारांगुली नकोत्पन्न नारायण दशाकृतिः महापाशुपतास्राग्नि निर्दग्धासुर सैनिका कामेश्वरास्त्र निर्दग्ध सवंडासुर शून्यका ब्रह्मोपेंद्र महेंद्राद्रि देव संस्तुत वैभवा हर नेत्राग्नि संदग्ध काम संजीवनौषधिः श्रीमद्वाग्भव कूटैक स्वरूप मुख पंकजा कंठाधकटि पर्यंत मध्यकूट स्वरूपिणी शक्तिकूटैकतापन्न कठ्यधोभागधारिणी मूल मंत्रात्मिका मूलकूटत्रय कलेवरा कुलामृतैक रसिका कुल संकेत पालिनी कुलांगना कुलांतस्था कौलिनी कुलयोगिनी अकुला समयांतस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्म ग्रंथि विभेदिनी मणिपूरांतरुदिता विष्णु ग्रंथि विभेदिनी आज्ञा चक्रांतरालस्था रुद्र ग्रंथि विभेदिनी सहस्राराम्बुजारूढ़ा सुधासाराभिवर्षिणी तटिलता समरुचि षट्चक्रोपरि संस्थिता महाशक्ति कुंडलिनी बिसतन्तुतनीयसी। भवानी भावना गम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिः भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शांभवी शारदाराध्या शर्वाणी शर्मदायिनी शांकरी श्रीकरी साध्वी शरच्चंद्र निभानना शांकरी श्रीकरी साध्वी शरच्चंद्र निभानना शातोदरी शांतिमती निराधारा निरंजना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शांता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपंचा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरंतरा निष्कारणा निष्कलंका निरुपाधिर्निरीश्वरा निष्कारणा निष्कलंका निरुपाधिर्निरीश्वरा निरागा रागमथनी निर्मदा मदनाशिनी निश्चिंता निरहंकारा निर्मोहा मोहनाशिनी निर्ममा ममताहंत्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निरावाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहंत्री सुखप्रदा दुष्टदूरा दुराचारशमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीः मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिः महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा। पंचप्रेतासनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञानधनरूपिणी ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्थाविवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोपत्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरी ईश्वरी सदाशिवा अनुग्रहदा पंचकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेष निमिषोत्पन्न विपिन्न भुवनवलिः उन्मेष निमिषोत्पन्न विपिन्न भुवनवलिः सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजज्ञारूपनिगमा निगमा पुण्या पुण्यफलप्रदा श्रुति श्रीमंत सिंदूरीकृत पदाब्जधूलिका सकलागम संदोहा शुक्ति सन्पूरमौलिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिका अनादिनिधना परिब्रह्मेन्द्र सेविता नारायणी नादरूपा नामरूपविवर्जिता ह्रींकारी श्रीमती रुद्या हेहोपाद्यविवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणी रस्या रणत्किङ्किनि मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसाग्नि रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगतीकन्दा करुणारससागरा कलावती कलालापा कांता कादंबरी प्रिया वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्ध्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संवृताशेषपाषाण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्मध्यानन्द सन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता ओढ्यानपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्यषोडशिकारूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयना कुमुदाह्लादकौमुदी भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्चक्तिश्चेतनारूपा चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृति सन्ध्या द्विजबृन्दनिषेविता। वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवना मदशालिनी मद्घूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तृष्टिः पृष्टिर्मतिधृतिः शान्तिः स्वस्तिमति कान्तिः नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती शोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गदिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भा वदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्योघवृता स्निग्धौ धनप्रिया. महावीरेन्द्र वरदा राकिन्यं भास्वरूपिणी मणिपुराब्ज निलया वदनत्रय संयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गूढान्य प्रीतमानसा समस्त भक्त सुखदा लाकिन्यं भास्वरूपिणी स्वादिष्ठानाम्बुज जगता चतुर्वक्त्र मनोहरा शूलाद्यायुध संपन्ना पीतवर्णाति गर्विता मेतोनिष्ठा मधुप्रीता बन्दिन्यादि समन्विता दध्यानासक्त हृदया ढाकिनी रूपधारिणी मूलाधाराम्बुजारूढ़ा पंचवक्त्रा हस्ति संस्थिता अंकुशादि प्रहरणा वरदादि निवेशिता मुग्धौदनासक्त चित्ता साक्षिण्यं भास्वरूपिणी आज्ञाचक्राब्ज निलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्य शक्ति समन्विता हरिद्रानैक रसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ल संस्थिता सर्वतोमुखी सर्वौधन प्रीतचित्ता याकिन्यं भास्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुति स्मृति रनुत्तमा। पुण्यकीर्ति पुण्यलभ्य पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धुविमोचनी बन्धुरालका विमर्शरूपिणी विद्या विहदादि जगत्प्रसूः सर्वव्याधि प्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या अचित्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहंत्री कमलाक्षनिषेविता तांबूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तिनिधिर्नियन्त्री निकलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञानगणरूपिणी माध्वीपानालस मत्था मातृकावर्णरूपिणी महाकैलासनिलया मृणाली मुददोर्लता महनीय दयामूर्तिर्महासाम्राज्यशालिनी महनीय दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्री षोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करीभूत कमलाकोटिसेविता शिरस्थिता चन्द्रनिभा पालस्तेन्द्रदनुप्रभा हृदयास्तरविप्रख्या त्रिकोणान्तरदीपिका हृदयास्तरविप्रख्या त्रिकोणान्तरदीपिका दाक्षायिनी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणानिधिः गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता कलात्मिका कलानाधा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमाशैलेन्द्रतनया गौरी गान्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपमुद्रार्चिता लीलाक्लुप्तब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दयुगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकायात्र विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैकस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राज्यकृपा राजपीठनिवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्या नटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जा रम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराद्वान्तरविप्रभा भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना रोगपर्वतदम्भोलिः मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महाशना। Aparna, Chandika, Chandamundasuranishudini, Ksharaksharathmika, Sarvalokeshi, Vishwadharini, Trivargadatri, Shubhaga, Trayambaka, Trigunatmika, Swargapavargada, Shuddha, Japa Pushpanibhakritihi, Ojovati, Dhyutidhara, Yajnarupa, Priyavrata, Duraradhya, Duradarsha, Patali Kusumapriya, Mahati, Merunilaya, Mandara Kusumapriya, Viraradhya, Viradrupa, Viraja, Vishwatomukhi, Pratyagrupa, Parakasha, Pranada, Pranarupini, Martanda Bhairavaradhya, Mantrininyastarajyadhuhu, Tripureshi, Jayatsena, Nistraigunya, Parapara. सत्य ज्ञानानंद रूपा सामरस्य परायणा कपर्दिनी कलामाला कामधूकामरूपिणी कलानिधि काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परंज्योति परंधामा परमाणु परात्परा पाशहस्ता पाशहंत्री परमंत्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वांतर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचंडाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पंचाशत् पीठरूपिणी विशृंखला विविक्तस्था वीरमाता वियत्प्रसुः मुकुंदा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भावरोगघ्नि भवचक्र प्रवर्तिनी छंदसारा शास्त्रसारा मंत्रसारा तलोदरी उदारकीर्तिरुद्धाम वैभवा वर्णरूपिणी जन्म मृत्यु जरा तप्त जन विश्रांति धायिनी सर्वोपनिषदुत्कृष्टा शांतयतीत कलात्मिका गंभीरा गगनांतस्था गर्विता गानलोलुपा कल्पना रहिता काष्ठा कांता कांतार्थ विग्रहा कार्याकारण निर्मुक्ता कामकेली तरंगिता कनकनकताटंका लीला विग्रहधारिणी अजा क्षय विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनी अंतर्मुख समाराध्या बहिर्मुख सुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालंबा स्वात्मा रामा सुधाश्रुतिः संसार पंक निर्मग्न समुद्धरण पंडिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयो निर्यो निलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कर्म्या नादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या। सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्याद्य समाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मंगलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञप्रिया पंचप्रेतमञ्चाधिशायिनी पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शंभुमोहिनी धरा धरासुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता क्षमात्मिका बंधूककुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिंदुतर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्या त्रिपुराश्री वशंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखंडेशी त्रिगुणांबा त्रिकोणगा अनघाद्भुत चारित्रा वाञ्छितार्थप्रदायिनी। अव्यातातिशयज्ञाता षडद्वातीतरूपिणी अव्याजकरुणामूर्ति प्रज्ञानद्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्यैकरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकञ्जवुः। ॐ श्री उमायै नमः। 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 ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। नारायणि नमोऽस्तुते। नारायणि नमोऽस्तुते। करचरणकृतं वा कायजं कर्मजं वा करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा क्षमस्व जय जय करुणाब्धे श्री महादेव शंभो। श्री महादेव शंभो। श्री महादेव शंभो। ॐ शांति शांति शांति। सर्वे जनाः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु।